ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಸ್ನೇಹಿತರೆ ಮೈ ಫುಡ್ ಆ್ಯಂಡ್ ಸ್ಪಿರಿಚುಯಾಲಿಟಿ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಓಂ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮೀ ದೇವಿ ಏನು ನಮೋ ನಮಃ ಸ್ನೇಹಿತರೆ ಇವತ್ತು ಅದ್ಭುತವಾದಂಥ ಧನುರ್ಮಾಸದ ಅಮಾವಾಸೆ ಮತ್ತು ಶುಕ್ರವಾರ ಬಂದಿರೋದ್ರಿಂದ ಬಹಳ ಅಂದ್ರೆ ಬಹಳ ಅದ್ಭುತವಾದಂಥ ದಿನ ಮಹಾಲಕ್ಷ್ಮಿ ನಾರಾಯಣನ ಸಮೇತ ಮಹಾಲಕ್ಷ್ಮಿನ ನೆನೆಸೋದು ಭಾಳ ಒಳ್ಳೆಯದು ಮಂತ್ರಗಳನ್ನು ಹೇಳೋದು ಸ್ತೋತ್ರಗಳನ್ನು ಹೇಳಿದ್ರೆ ಮಹಾಲಕ್ಷ್ಮಿ ಪ್ರಸನ್ನ ಹಳಾಗ್ತಾಳೆ ಇಂಥ ಅದ್ಭುತವಾದಂಥ ದಿನ ನಾನು ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮಿ ಸ್ತೋತ್ರವನ್ನು ಹೊಂತೀನಿ ಈ ಸ್ತೋತ್ರವನ್ನು ತಪ್ಪದೆ ಎಲ್ಲರೂ ನೀವು ಹೇಳ್ಕೊರಿ ಇವತ್ತು ನಾನು ವಿಡಿಯೋ ಹಾಕೋದು ಸ್ವಲ್ಪ ಲೇಟ್ ಆಯಿತು ಹಾಗಾಗಿ ಸಾಯಂಕಾಲ ಕೈಕಾಲು ಮುಖ ತೊಳ್ಕೊಂಡು ದೀಪ ಹಸ್ತಿರೋಲ್ಲ ಅವಾಗೆಲ್ಲರೂ ತಪ್ಪದೆ ಈ ಸ್ತೋತ್ರವನ್ನು ಹೇಳಿ ಮಹಾಲಕ್ಷ್ಮಿಯ ಕೃಪೆಗೆ ಪಾತ್ರ ಆಗ್ರಿ ಸ್ನೇಹಿತರೆ ಬರೀ ಸ್ತೋತ್ರ ಯಾವ ಥರ ಇದೆ ಅಂತ ನೋಡೋಣ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮಿ ಸ್ತೋತ್ರ महेन्द्रवाच नमः कमलवासिन्ये नारायणै नमो नमः कृष्णप्रियाय साराय पद्मायै च नमो नमः पद्मपत्रेक्षणाय च पद्माशायै नमो नमः पद्मासनाय पद्मिने वैष्णवे च नमो नमः सर्वसम्पत्स्वरूपायै सर्वधात्रे नमो नमः सुगधाये मोक्षधायै सिद्धिधायै नमो नमः हरिभक्त प्रदात्र्यै च हर्षधात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णशोभाश्वरूपायै रत्नाढ्यायै नमो नमः सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः सस्याधिष्ठा पितृदेवै च सस्यलक्ष्म्यै नमो नमः नमो बुद्धिस्वरूपायै बुद्धिधायै नमो नमः वैकुण्ठे च महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरीन्द्रगेहे राजलक्ष्मीनृपालये ग्रहलक्ष्मी च ग्रहीणां गेहे च ग्रहदेवता सुरभिः सागवाम् माता दक्षिणायज्ञकामिनी अदितिधेवर्माता त्वं कमला कमलालये स्वाहा त्वं च हविर्धाने कव्यधाने स्वधा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्तप्रधात्वं च हरिदास्य प्रधापरा यया विना जगत्सर्वं भस्मीभूतमसारकं जीवनवृत् ष्टुं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा हि सर्वबान्धवरूपिणी यया विना न सम्भाष्यो बान्धवैर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्तः सबान्धवः धर्मार्थकाममोक्षणां त्वं च कारणरूपिणी स्तनं धयानां त्वं माता शिशूनां शैशवे यथा तथा त्वं सर्वधा माता सर्वेषां सर्वविश्वतः त्यक्तस्तनो मातृहीनः स चे जीवति धैवतः त्वया हीनो जनः कोऽपि नः जीवत्येव निश्चितं सुप्रसन्नस्वरूपात्वं मे प्रसन्नाभवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी वयं यावत्त्वयाहीना बन्धुहीनाच्च भिक्षुकः सर्वसम्पद्विहीना च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि पुत्रान्म्यहं च देहि वै कामं देहि देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं सर्वाधिकारमेवं वै प्रभावां च प्रतापकं जयं पराक्रम्यं युद्धे परमैश्वर्यमैव च इत्युक्त्वा तु महेन्द्रच्च सर्वैः सुरगणैः सह न नामसाश्रुनेत्रोऽयं मूर्ध् चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः सर्वे च परिहारं सुरार्तेः च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमाला मनोहरां केशवाय धदौ लक्ष्मीः सन्तुष्टा सुरसंशदी युयुर्धवाच्च स्वं स्वं स्थानं च नारद देवी ययौ हरे क्रोढम् पृष्ठाक्षिरोदशायिनः इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः नरः कुबेरतुल्यः स भवेन्द्राजराजेश्वरो महान् सिद्धस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः पञ्चलक्षजपेन्नैव स्तोत्रासिद्धिर्भवेन्नृणाम् सिद्धस्तोत्रं यदि पटेन्नासमेकं च सं संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः इति श्री ಬ್ರಹ್ಮವೈವರ್ತಿಪು ಮಹಾಪುರಾಣಿ ದ್ವಿತೀಯ ಪ್ರಕೃತಿ ಖಂಡೆ ನಾರದ ನಾರಾಯಣ ಸಂವೇ ಏಕೋನಚತ್ರಿಂಶ್ತಮೋಧ್ಯಾ ಮಹೇಂದ್ರಕೃತ ಶ್ರೀಮಹಾಲಕ್ಷ್ಮೀಸ್ತೋತ್ರ ಸಂಪೂರ್ಣ ಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು ಥ್ಯಾಂಕ್ಸ್ ಫಾರ್ ವಾಚಿಂಗ್ ಸ್ನೇಹಿತರೆ ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಜೈ ಶ್ರೀ ಕೃಷ್ಣ ಮತ್ತೆ ಇನ್ನೊಂದು ವಿಡಿಯೋದೊಳಗೆ ಸಿಗುತ್ತೇನೆ